इस वीडियो को इग्नोर ना करें, पूरा ज़रूर देखें। ओम गणेशाय नमः, ओम गणनाथाय नमः, ओम गणाध्यक्षाय नमः, ओम विघ्नराजाय नमः, ओम विनाकाशाय नमः, ओम धूमकेतवे नमः, ओम गणाध्यक्षाय नमः, ओम फालचंद्राय नमः, ओम गजाननाय नमः, ओम वक्रतुंडाय नमः, ओम शूर्पकर्णाय नमः, ओम हेरंबाय नमः, ओम स्कंदपूर्जाय नमः, ओम सिद्धिदाताय नमः, ओम बुद्धिदाताय नमः, ओम विघ्नहत्रे नमः, एकदंताय नमः, ओम द्वेमातुराय नमः, ओम हरिद्राय नमः, ओम गणनाथाय नमः, ओम गजकर्णाय नमः, ओम लंबोदराय नमः, ओम विकटाय नमः, ओम विघ्ननाशाय नमः, ओम विनीताय नमः, ओम कपिलाय नमः, ओम कपिशाय नमः, ओम कामनाशाय नमः, ओम सुमुखाय नमः, ओम दुर्मुखाय नमः, ओम बुद्धिप्रियाय नमः, ओम बुद्धिनाथाय नमः, ओम गणप्रियाय नमः, ओम महागणपतये नमः, ओम शंभुपुत्राय नमः, ओम शिवप्रियाय नमः, ओम अनंताय नमः, ओम सिद्धाय नमः, ओम सिद्धिविनायकाय नमः, ओम देवदेवाय नमः, ओम यशस्कराय नमः, ओम ध्येयाय नमः, ओम ज्ञानिनाय नमः, ओम ज्ञानप्रियाय नमः, ओम योगेश्वराय नमः, ओम महोदराय नमः, ओम वरदाय नमः, ओम शुभदाय नमः, ओम भक्तवत्सल्याय नमः, ओम चिंतामणये नमः, ओम गणेश्वराय नमः, ओम कुमारगुरुवे नमः, ईशानश्रुताय नमः, ओम सिद्धिकराय नमः, ओम त्रिलोचनाय नमः, ओम भक्तपालाय नमः, ओम दीनदयावले नमः, ओम अनंत चिद्रूपाय नमः, ओम अव्ययाय नमः, ओम अच्युताय नमः, ओम अमेयाय नमः, ओम अविनाशिने नमः, ओम भक्तार्तिहरणाय नमः, ओम शिवात्मजाय नमः, ओम गणेश्वराय नमः, ओम सर्वस्वराय नमः, ओम सर्वसिद्धिप्रदाय नमः, ओम भक्तकृपा कराय नमः, ओम शांताय नमः, ओम शाश्वताय नमः, पराय नमः, ओम ज्योतिर्मयाय नमः, ओम भक्तप्रियाय नमः, ओम भक्त हिताय नमः, ओम मंगलमूर्तये नमः, ओम मंगलदायकाय नमः, ओम शुभानाय नमः, ओम सर्वमंगलाय नमः, ओम विश्वकर्ता नमः, ओम विश्वभर्ते नमः, ओम विश्वहर्ते नमः, ओम विश्वसाक्षिणे नमः, ओम विश्वनायकाय नमः, ओम अव्यक्ताय नमः, ओम व्यक्ताय नमः, ओम सनातनाय नमः, ओम अनादय नमः, ओम अद्वैताय नमः, ओम भक्तसुलभाय नमः, ओम सुलभाय नमः, ओम सुगमाय नमः, ओम सुशीलाय नमः, ओम शुद्धदाय नमः, ओम सुव्रताय नमः, ओम ज्ञानमूर्तये नमः, ओम ज्ञानगम्याय नमः, ओम सर्वज्ञानाय नमः, ओम सर्वसिद्धाय नमः, ओम सिद्ध सेविताय नमः, ओम सिद्धविनायक नमः, ओम गणाधियाय नमः, ओम गणाध्यक्षाय नमः, ओम सर्वकार्य कर्ते नमः, ओम सर्वकार्य सिद्धये नमः, ओम सर्वविघ्नाशाय नमः, ओम कारकाय नमः, ओम भक्ताभीष्टप्रदाय नमः, ओम श्री गणेशाय नमः। बोलो गणपति बाप्पा मोरया।